ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णिकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्ष भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि पूजारम्भे विवाहे च प्रवेशे निर्गमे तदा सङ्ग्रामे सङ्कटश्चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं सतिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभिद्युतादित्यर्थं पूजितो यादुरादुरै सर्वविघ्नहरस्तस्मै गणाधिपतये नमो नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। सर्वदा सर्वकार्येषु नादिते मङ्गलम् एतामृतयस्तो भगवान् मङ्गलायतनो हरिः। तदैव लग्नं सुदिनं तदैव ताराबलं चन्द्रबलं तदैव विद्याबलं दैबलं तदैव लक्ष्मीपतेति स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः एतामिन्देवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेतुरा कृष्णो यत्र पार्थो धनुर्धरा तत्र त्रिविजयोर्भूतिर्ध्रुवनेतिर्मतिर्मम। अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं। स्मृते सकलकल्याणं भाजनं यत्र न जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं। सर्वे स्वारम्भकारेषु श्रेयस्ति भुवनेश्वरा देवादिजन्तु नाचिद्यं ब्रह्मेशान जनार्दनः। विद्वेतं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिकां। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्मा विष्णुमहेश्वरान् सरस्वती प्रणम्यादौ धर्मकार्याचित्तये। षड्षट्टं महाकाय कल्पान्तरधैनोपमां भैरवाय नमस्तुभ्यमनुज्ञां दातुमर्हति। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गात्मा शिवा धात्री स्वाहा स्वदा नमोऽस्तु ते। लाल देह लाली लसै अरुधर लाल लंगूर वज्र देह दानव दलना जय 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 कपिशोर। मनोजवं मारुततुल्य वेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं दानरयोथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीचित्रकूटं शरणं प्रपद्ये। स्वस्त श्रीमन्महागणाधिपतये नमो नमः।